Namaskar. A hearty welcome to Sahitya Academy's Webline Literature series. Today, we are going to witness the Sanskrit poetry fragrance in form of a literary forum program in Sanskrit. To share their poetic essence, we have in our midst Professor Haridat Sharma ji, Dr. Navalata ji, and Professor Rani Sadasiv Murthy ji. First and foremost, Professor Haridat Sharma ji. An international reputed Sanskrit scholar, Sri Haridat Sharma ji wrote 12 books, both critical and creative. He was invited by many foreign countries to give guest lectures on various aspects of Sanskrit. He was bestowed with the Sahitya Academy's award and many awards by various noted literary bodies. He worked as a professor and HOD of Sanskrit at Allahabad University for more than 37 years. Now, I request Professor Haridatta Sharma ji to read out his poetry in Sanskrit. Professor Haridatta Sharma. विषमयो निज संपातो रे निज संपातो रे एष राक्षसो बहु दुर्दम्यो एष राक्षसो बहु दुर्दम्यो कठिन निग्रहैरपि नियम्यो प्रबल हलाहल दिग्धो व्यालः प्राण घातक क्रूर कराल प्राण घातक क्रूर कराल संप्रति भूमंडले वाति बहु दूषित वातो रे वायुमंडले नवो विषाणु कुताया तो रे प्रथमं रुजा साक्रमचीनं बहुसाधन संयुतमपि दीनं ईरानं इटलीं च स्पेनं फ्रांस जर्मनीं तथा ब्रिटेनं ह्यमेरिका राज्य जीवने झंझावातो रे देशे देशे कृतो विषमयो निज संपातो रे विषाणु कुतायातो रे गुहाने विषश्चंदनं पुरं पेरिसं चांग्लनंदनो रोमदग्धं यथा खांडवं न्यूयॉर्के यमराज तांडवं न स्थानं शिष्टं क्वनुखातः शवसंघातो रे वायुमंडले नभो विषाणु कुतायातो रे मृतकानां संख्या विवर्धिता महाशक्तिमत्ता सुमर्दिता ट्रम्पो राष्ट्रपतिर्विभ्रांत म्लानमुखश्च लक्ष्यते क्रांत विविध चिकित्सोपायानां हम भावो जातो रे देशे देशे विषमयो संपातो रे विषाणु कुतयातो रे
सकलं भारतमप्याक्रान्तं सकलं भारतमप्याक्रान्तं द्रुतं प्राविशत् प्रान्तं प्रान्तं मोदी कुरुते राष्ट्राह्वानं मोदी कुरुते राष्ट्राह्वानं सम्पूर्णे देशे प्रतिपादनं सम्पूर्णे देशे प्रतिपादनं निष्क्रमणं वर्जितं निष्क्रमणं वर्जितं बहिः स्यात् कलुषितवातो रे कुत आयातो रे विषाणुः कुत आयातो रे विषाणुः कुत आयातो श्रमिका दैनिक वृत्ति विहीना श्रमिका दैनिक वृत्ति विहीना उदर पोषणे शक्तादीना उदर पोषणे शक्तादीना ग्रामान् प्रतिधाविता पदाता ग्रामान् प्रतिधाविता पदाता विविधा भावै ग्रस्ता व्राता विविधा भावै ग्रस्ता व्राता विकल विवश दरिद्र सम्मर्द विकल विवश दरिद्र सम्मर्द पथिषु प्रयातो रे वायुमण्डले नवो विषाणु कुत आयातो रे विषमयो मातो रे नैरुध्यति भुवि विष विसर्पणम् नैरुध्यति भुवि विष विसर्पणम् परितो रोधक रस प्रसर्पणम् परितो अन्यथा रोग निवारण सेवा बद्धा रोग निवारण सेवा बद्धा युद्धरता नमनीयास्तै युद्धरता नमनीयास्तैर्वै देशस्त्रातो रे वायुमण्डले नैवो विषाणु कुत आयातो रे कुत आयातो रे मृता रुजा पीडिता तु माता मृता रुजा पीडिता तु माता क्रन्दति कापि मृतो मे भ्राता क्रन्दति कापि मृतो मे भ्राता जनहीना शून्या पन्थाना वृद्धा भुवि भ्रमन्तः श्वानः वृद्धा भुवि भ्रमन्तः श्वानः शक्तिशाली देशानां शक्तिषु शक्तिशाली देशानां शक्तिषु भृशं निपातो रे कुत आयातो रे विषाणु कुत आयातो रे विश्वे व्याप्तो हाहाकार विश्वे व्याप्तो हाहाकार निज जनहानिषु जनचीत्कार निज जनहानिषु जनचीत्कार पूर्वं यत्रोत्सवा विलासा धीमास्तत्र तु मृत्योर्वासा धीमास्तत्र तु मृत्योर्वासा पुरं पुरं यमसदनो जातं पुरं पुरं यमसदनो जातं कालविघातो रे कुत आयातो रे जनसंघातो रे संसारे संचरणो बद्धं संसारे संचरणो बद्धं वायुमयी तलयानं रुद्धं वायुमयी तलयानं रुद्धं अर्थतंत्र मधिकं विध्वस्तं शासनतंत्रं चास्तव्यस्तं शासनतंत्रं चास्तव्यस्तं काकं रक्षेत् परमाशयो वज्राघातो रे कुत आयातो रे विषाणु कुत आयातो रे तो मारक रोग किं वा प्रलय
मारक रोग किं वा प्रलय जनो जनो जातो भविष्यभय जनो जनो जातो भविष्यभय जगद रक्ष जगदीश संकटात् पाहि पुल्ल कुसुमं कुकंटकात् पाहि पुल्ल कुसुमं कुकंटकात् तव सृष्टे संहार प्रचलति तव सृष्टे संहार प्रचलति पुत्र यातो रे वायुमंडले नभो विषाणु कुत आयातो रे देशे देशे कृतो विषमयो निर्संपातो रे विषाणु कुत आयातो रे। धन्यवादान् नैकधन्यवादान् अर्पयामि हरदत्त महाभागाय। तदनन्तरं Dr. Navlata ji. Dr. Navlata has published 12 books. She also pens the Sanskrit and Hindi languages in form of poems, fictions, and articles and other published articles in reputed journals and e-journals. And she has given some programs and which are broadcasted in Lucknow Akashvani. She was awarded by Delhi Sanskrit Academy, Uttar Pradesh Sanskrit Sansthan, Bharatiya Siksha Mandal, and many other literary associations and organizations. She worked for about 37 years as Sanskrit faculty in VSSD College of Kanpur. Now she is the honorary member of Executive Board of Uttar Pradesh Sanskrit Sansthan, Lucknow. Now, may I request Dr. Navlata ji to read out his poems. विना भूमिकां विजयतेतरां भारत देशः इति समसामयिक संदर्भे कोरोनोन्मूलनक्रतोरिह यजमानः श्रीमान् विजयतेतरां देशोऽस्माकं शक्तियुक्तिधृतिमान् कोरोनोन्मूलनक्रतोरिह यजमानः श्रीमान् विजयतेतरां देशोऽस्माकं शक्तियुक्तिधृतिमान् रुग्णालय वेदिका सहस्रे दिवानिशं यतमाना क्रतो स्वरूपं किमस्ति रुग्णालय वेदिका सहस्रे दिवानिशं यतमाना होतारो विषजः परस्परं सर्वान् संजानाना हावं हावं गदातुराणां रक्षन्ति प्राणान् विजयतेतरां देशोऽस्माकं शक्तियुक्तिधृतिमान् विजयतेतरां नरेन्द्र मोदी प्रीतिनीतिर्मतिमान् गतप्रमादा प्रजागरन्तो वेक्षन्ते सुरराजम् अहो यक्ष रक्षांसि नियन्तुं ह्यारक्षका समाजम् उद्गातार प्रबोधयन्तः पीडयन्ति देवान् विजयतेतरां देशोऽस्माकं प्रीतिनीतिमतिमान् शक्तियुक्तिधृतिमान् स्वच्छ निर्मल सैनिटाइजेशन चलति इदानीं स्वच्छ निर्मलं विषाणुमुक्तं वातावरणं कर्तुम् अध्वर्यो विकारिणो मौनं सर्वं विषमपहर्तुं प्रक्षालने रता नक्तन्दिव अविगणय्य नैजान् विजयतेतरां देशोऽस्माकं शक्तियुक्तिधृतिमान् ब्रह्मा कोस्ति यः सहस्रशीर्षा सहस्रमुखनेत्रकरोऽन्तर्यामी परमेश्वरः स्वयं ब्रह्मास्य क्रतोरनन्तो कामी यजमानं प्रेरयन् प्रतिक्षणमवेद्योऽपि विद्वान् विजयतेतरां देशोऽस्माकं शक्तियुक्तिधृतिमान् अस्य मंत्रः अस्ति कश्चित् एका युक्तिः राष्ट्रियैकता एका युक्तिः राष्ट्रियैकता एकैवेच्छा शक्तिः एको मंत्रः गृहेव तिष्ठत लक्ष्यं रोगनिवृत्तिः
इदन्न मम राष्ट्रायेति स्वर समवायः श्रुतिमान् विजयते तरां देशोऽस्माकं शक्तियुक्तिधृतिमान् प्रीतिनीतिर्मतिमान्। अन्तिमं तावदस्य ओमिति शब्दं प्रणववाचकम् ओमिति शब्दं प्रणववाचकं भक्त्या समुच्चरन्तः पञ्चजना इह स्वाहाकारं क्षणे क्षणे कुर्वन्तः अवस्थाय गेहेषु निर्भयं रक्षन्तु स्वप्राणान् अवस्थाय गेहेषु निर्भयं रक्षन्ति प्राणान् विजयते तरां देशोऽस्माकं विजयते तरां भारते देशः शक्तियुक्तिधृतिमान् नीतिरीतिमतिमान्। एका लघुगीति इतोपि समयः अस्ति। जीवनशक्ति इति शीर्षकात्मिकाम्। कालगतिं बोधयत्यनुपलं टिक् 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 इति घटी याति न जाने केन पथेयं मम जीवनशकटी याति न जाने केन पथेयं मम जीवनशकटी तिमिराञ्चला रजन्यायाता पुनरपि च प्रातः क्वचिदाप्तपे क्वचित् छायायां दिवसः सञ्जातः सूत्रधार निर्देश नियमिता नटयति नियति नटी याति न जाने केन पथेयं मम जीवन शकटी बहुसंभार सर्वेषां जीवनस्य गतिः तदेव अस्ति। बहुसंभार भार संरुद्धा परिश्रांत वृषला उच्चावचे स्खलन्ति जीर्णा सर्वतोऽपि विकला दुर्नियम्यतामेति दृश्यते चाग्रे महातटी याति न जाने केन पथेयं मम जीवन शकटी सायासेन श्रम संरचिता पथि विश्राम करी अवकाशच्छिद्राया हिंसेरण्ये निष्प्रहरी झंझावात शतैरुच्छिन्ना जीर्णा पर्णकुटी याति न जाने केन पथेयं मम जीवन शकटी पुनश्च धाराधर प्रवर्षति मेघश्चैति महावातः आरब्धस्तदपीह सकम्पः शीतसमुद्घातः कदा कालमाश्रयं प्रदास्यत्येषा पंचवटी कदा कालमाश्रयं प्रदास्यत्येषा पंचवटी याति न जाने केन पथेयं मम जीवन शकटी अधो मूल विस्तारमधो नहि पान्थोऽपि श्रयते बहुफलेऽपि पक्वेनास्वाद्ये नैव कोऽपि रमते नैव कोऽपि दयते निष्पुष्पस्तिष्ठत्येकाकी विपिने वृद्धजटी याति न जाने केन पथेयं मम जीवन शकटी अन्तिमं सततं गतिशीला निगुह्य निज कथा व्यथा भारम यथापेक्षमुद्धर्षितु काम यथापेक्षमुद्धर्षितु कामः कुरुते संहारम् निह्नोतुं नेपथ्य प्रपंचम सिद्धा यथापटी याति न जाने केन पथेयं मम जीवन शकटी कालगतिं बोधयत्यनुपलं टिक् टिक् टिगिति घटी याति न जाने केन पथेयं मम जीवन शकटी। धन्यवाद। Thanks a lot, ma'am. Thanks, Dr. Navlata ji, for recitating the Sanskrit poems in a mellifluous voice. Now it's a turn of Professor Rani Sadasivamurthy ji. Scholar of multilingual knowledge, Professor Rani Sadasivamurthy ji has penned 10 Sanskrit poetry books, 20 Sanskrit dramas, 3 Telugu books, and 10 English books. He has edited Vedavyasa's Mahabharata in 20 volumes in both Sanskrit and Telugu languages.
The most successful project was electronic text of the Mahabharata with hyperlinks. He directed a play called Hidimba Bhimasenam, produced by National Sanskrit University, Tirupati. He toured many foreign countries on their invitations. He has received many awards for his relentless service to Sanskrit language. Out of all of them, Sahitya Akademi's Translation Award in 2016 is one of those prestigious awards that he has received. Presently, Professor Rani Sadasivamurthy ji is working as a head department of Sanskrit and Dean of Academic Affairs at National Sanskrit University, Tirupati. Now, may I request Dr. Rani Sadasivamurthy ji to recitate the Sanskrit poems. अत्र विराजमानेभ्यः सर्वेभ्यः अपि सहृदयेभ्यः नमः। अधुना अहं स्वविरचितान् कांश्चन श्लोकान् श्रावयिष्यामि। अवश्यं। आदौ रामायणे विद्यमान सप्तकाण्ड नामभिः मुद्रालङ्कारयुक्तः एकः श्लोकः। बालेन्दुर्मुनियागरक्षणचणः बालेन्दुर्मुनियागरक्षणचणः सीतामनोब्जालिराट् सायोध्यापुर सर्वसौख्यविरतोरण्यौकसां पालकः। एतावत्पर्यन्तं बाल अयोध्या अरण्य पदानि आगतानि। अनन्तरं किष्किन्धेश सुहृत् सुसुन्दर विभुः युद्धे वधीद् रावणम्। किष्किन्धेश सुहृत् सुसुन्दर विभुः युद्धे वधीद् रावणम्। रामो राघव पारिजात रमणो लोकोत्तरः पातु नः। रामो राघव पारिजात रमणो लोकोत्तरः पातु नः इति। अनन्तरं वृष्टिभेदाः बहवः वर्तन्ते, तथैव कविताभेदाः अपि बहवः सन्ति। अतः वृष्टिभेदवत् कविताभेदः कथं वर्तन्ते इति अग्रिमश्लोके समर्प्यते। आसारः खण्डवृष्टिः करकमयजला कुम्भधारान्विते द्वे चित्रो जालप्रपातौ सजलचरगतिः वर्तुलो चण्डवृष्टिः। तद्वत् साहित्यलोके बहुविधगतिभिः निर्गता काव्यवाणी प्रावृण्णारीव रम्या कविहृदय सुधा सागरोत्पन्न कन्या। शोभनम्। प्रावृण्णारीव रम्या कविहृदय सुधा सागरोत्पन्न कन्या। वृष्टिभेदः आसारः खण्डवृष्टिः करकवृष्टिः कुम्भवृष्टिः धारावृष्टिः चित्रवृष्टिः जालवृष्टिः प्रपातवृष्टिः सजलचर वृष्टिः वर्तुलवृष्टिः चण्डवृष्टिः इति बहुप्रकार वृष्टिभेदाः सन्ति। तथैव कवितासु अपि तावत् कविवाण्यामपि आसारकविता खण्डकविता करकमय कविता कुम्भकविता कुम्भधारा कविता एवं चित्रकविता जालप्रपात कविता एवं रीत्या नाना प्रकाराः सम्भवन्ति इति तावत् तत्र साम्यं निरूपयित्वा मया अयं श्लोकः विरचितः। इदानीं करोना विलयात् पुनर्नवतां गच्छेत् लोकः इति आशंसा काचित्। वनं शुष्कं जीर्णं शिशिरसमये पर्णरहितं वसन्ते धत्ते तत् नवकिसलयैः माधवकलाम्। वनं शुष्कं जीर्णं शिशिरसमये पर्णरहितं वसन्ते धत्ते तत् नवकिसलयैः माधवकलाम्। करोना क्लेशस्तं शिथिलदलितं जीवनमिदं करोना क्लेशस्थं शिथिलदलितं जीवनमिदं तथा मोद्यायत्तं वहति नवतां वैभवरमां। तथा मोद्यायत्तां
वहति नवतां वैभवरमाम् इति। अनन्तरं तुष्टिभेदाः बहवः वर्तन्ते। तुष्टिः नाम सन्तृप्तिः। सन्तृप्तिः कीदृशी भवति इत्यत्र उत्तमानां तुष्टिः, सामान्यानां तुष्टिः, दुष्टानां तुष्टिः इति त्रिषु प्रकारेषु वर्तते। अतः उत्तमानां तुष्टिः कथं भवति इति चेत् तुष्टिः सर्वसुखागमी प्रमुदिते देवे सदा तोषणे। तुष्टिः सर्वसुखागमी प्रमुदिते देवे सदा तोषणे। तुष्टिः लोकहितार्थ साधन विधौ तुष्टिः सतां संगमी। तुष्टिः सज्जन पाद सेवन रतौ सद्ग्रंथ संसेवने। तुष्टिः सज्जन पाद सेवन रतौ सद्ग्रंथ संसेवने। तुष्टिर्वेद महोपदेश मनने। तुष्टिर्वेद महोपदेश मनने यैतत् सतां सुरतम् इति सत्पुरुषाणां तुष्टिः एवं भवति। अनन्तरं सामान्यानां तुष्टिः तुष्टिः स्वार्थ सुखाप्तिलेश कलने। तुष्टिः स्वलाभार्जने। तुष्टिः सन्तति पालने निज कथा लापे स्वकीर्तिस्तवे। तुष्टिः सन्तति पालने निज कथा लापे स्वकीर्तिस्तवे। तुष्टिः स्वोदर पूरणे स्वदयिता संगे समालिंगने। तुष्टिः स्वोदर पूरणे स्वदयिता संगे समालिंगने। तुष्टिः स्वेन्द्रिय पोषणे गतिरियं सामान्य संसारिणाम्। अनन्तरं दुष्टानां तुष्टिः कथं भवति? तुष्टिः मादक सेवने मदमये वृत्तेभिः संचारणे। तुष्टिः मत्सर चेष्टिते परसति मोहे च कामे सुखे। तुष्टिर्मादक सेवने मदमये वृत्तेभिः संचारणे। तुष्टिः मत्सर चेष्टिते परसति मोहे च कामे सखे। तुष्टिः दुर्बल पीडने परिभवे क्रोधाग्निदग्धावनौ। तुष्टिर्दुर्बल पीडने परिभवे क्रोधाग्निदग्धावनौ। तुष्टिर्लोभ विलुण्ठिते परधने रीतिस्त्रियं दुष्कृताम् इति। अनन्तरम् अस्माकं प्रयामः प्रयामः इति एकं लघुगीतम्। एतदपि भुजङ्गप्रयाते लिखितमस्ति। पराधीनता मुक्तदेशे वसन्तः सदा स्वात्मशक्त्या सदा शाशुभान्तः। पराधीनता मुक्तदेशे वसन्तः सदा स्वात्मशक्त्या सदा शाशुभान्तः। स्वदेशस्य रक्षा सुदीक्षां वहन्तः वयं मातृभूत्यै प्रयामः प्रयामः। वयं मातृभूत्यै प्रयामः प्रयामः। महात्यागिनो योगमार्गे वसन्तः समस्तस्य विश्वस्य भाग्यं दिशन्तः। महात्यागिनो योगमार्गे वसन्तः समस्तस्य विश्वस्य भाग्यं दिशन्तः। मुदा भारतीं येष्टुवन् धन्यमान्याः हृदा तां स्मरन्तः प्रयामः प्रयामः। हृदा तां स्मरन्तः प्रयामः प्रयामः। महोत्तुंग हेमाद्रिभूषा सुमस्तां स्फुरद्दिव्य काश्मीर सिन्दूर फालाम्। महोत्तुंग हेमाद्रिभूषा सुमस्तां स्फुरद्दिव्य काश्मीर सिन्दूर फालाम्। समुद्रस्य वेला सुचेलाञ्चिताम्बां समुद्रस्य वेला सुचेलाम्बिताम्बां नमस्कृत्य भक्त्या प्रयामः प्रयामः। नमस्कृत्य भक्त्या प्रयामः प्रयामः। कलावाहिनीं नृत्यगीतामृताब्धिं कलावाहिनीं नृत्यगीतामृताब्धिं महाकाव्य साहित्य हेमाद्रिमालां महाकाव्य साहित्य हेमाद्रिमालां महोत्तुंग शास्त्रोक्ति शृंगोत्तमांगीं महोत्तुंग शास्त्रोक्ति शृंगोत्तमांगीं भजन्तस्तुवन्तः प्रयामः प्रयामः।
भजन्तस्तुवन्तः प्रयामः स्वकर्माभिरक्तः स्वधर्मे चरन्तः स्वयं मोदमानाः परान् मोदयन्तः स्वकर्माभिरक्तः स्वधर्मे चरन्तः स्वयं मोदमानाः परान् मोदयन्तः सुसंकल्पचित्तः सुहृद्भावपूर्णः वयं भारतीयाः प्रयामः इमां जन्मभूमिं महासस्य पूर्णं सुवर्णादि सम्पत् सुखावासरम्याम् इमां जन्मभूमिं महासस्य पूर्णं सुवर्णादि सम्पत् सुखावासरम्याम् स्मरन्तो नमन्तो भुवं प्रीणयन्तः स्मरन्तो नमन्तो भुवं प्रीणयन्तः सदाचारवन्तः प्रयामः सदाचारवन्तः प्रयामः सदाचारवन्तः प्रयामः नमस्कारः नैक धन्यवाद अर्पयामि प्रोफेसर सदाशिवमूर्ति महाभागाय धन्यवाद on behalf of Sri Dr. K. Srinivas Rao ji, the most respectable secretary, Sahitya Academy, I thank all of you for sparing your valuable time to get participated in this online program. And I also thank once again all of you for recitating and sharing the poetic fragrance of Sanskrit language with everyone. So thanks once again. But at the same time, I would conclude this program with a conclusion note that सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। धन्यवादाः। नमस्कारः। धन्यवादः।